नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यतोऽन्वयातरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ने स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र हृदिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादामृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षितां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनाम्। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासदां पुरदो मम। भूतैर्महद्भिर्यायिमा पुरो विभुः निर्मायस्येति यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृष्णिष्ट भगवान् वचासि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। श्रीशुक उवाच एवं ब्रुवाणं मैत्रेयं द्वैपायनः सुदोबुधः प्रीणयन्निव भारत्या विदुरप्रत्यभाषत। विदुर उवाच ब्रह्मन् कथं भगवद चिन्मात्रस्याविकारिणः लीलया चाभियुज्येरन् निर्गुणस्य गुणाक्रियाः क्रीडायाम् उद्यतो भास्य कामचिक्रीडिशान्यतः त्वदस्तृप्तस्य च कथं निवृतस्य सदान्यतः अस्राक्षीद् भगवान् विश्वं गुणमय्यात्ममायया तया संस्थापयत्येतद् भूय प्रत्यपिधास्यति देशतः कालतो योऽसा अवस्थादत्वतोऽन्यतः अविलुप्तावबोधात्मा सायुज्येता जया कथं भगवानेक एवैष सर्वक्षेत्रेष्वस्थितः अमुष्यद्दुर्भगवत्वं वा क्लेशो वा कर्मभिः कुतः
एतस्मिन् मे मनो विद्वन् विक्षिक्यते ज्ञानसङ्कटे तन्नः पराणुद विभो कश्मलं मानसं महत्। श्रीशुक उवाच स इत्थं चोदितक्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तः स्मयन्निवगदस्मयः। मैत्रेय उवाच सेयं भगवतो माया यन्न येन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यं मुदबन्धनं यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टु स्वशिश्चरच्छेदनादिकः यथा जले चन्द्रमसः कबादिस्तत्कृतो गुणः दृश्यते सन्नभिद्रष्टुर् आत्मनो नात्मनो गुणः स वै निवृत्तिधर्मेण वासुदेवानुकम्बया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह यदेन्द्रियोपरामोध द्रष्ट्रात्मनि परे हरौ विलीयन्ते तदा क्लेशा संसुप्तस्येव कृत्स्नशः अशेषः संक्लेशशमं विदत्ते गुणानुवादश्रवणं मुरारे कुतः पुनस्तच्चरणारविन्द परागस्येवारतिरात्मलब्धा। विदुर उवाच संचिन्न संशयो मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन् मनो मे सम्प्रधावति साध्वेतद्याहृतं विद्वन् नामत्माययनं हरेः आभाद्य पार्थं निर्मूलं विश्वमूलं न्ययद्बहिः यश्च मूढतमो लोके यश्च बुद्धे परं गतः तावुभौ सुगमेधेते क्लिश्यत्यन्तरितो जनः अर्थाभावं विनिश्चित्य प्रतीतस्याभिनात्मनः तां चापि युष्मच्चरण सेवयाहं पराणुदे यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिसासो भवेतीव्रः पादयोर्व्यसनार्दनः दुरापाह्यल्पतसपवसः सेवा वैकुण्ठवर्त्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रम्मकात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्राङ्ख्यूरुबाहुकं यत्र विश्व इमे लोका सविकासं समासते यस्मिन् दशविधः प्राणः सेन्द्रियार्थे स्त्रियत्रिववत् त्वयेरितो यदो वर्णा तद्विभूतिर्वदस्व नः यत्र पुत्रैश्च पौत्रैश्च न पितृभः सह गोत्रजैः प्रजाभिजित्राकृतय आसन्याभिरिदं तदं प्रजापतीनां सप्ततिश्चक्ले कान् प्रजापतीन् प्रजाकां सर्गांश्चैवानुसर्गांश्च मनून्मन्वन्तराधिपान् एतेषामभिवंशाश्च वंशानुच्चरितानि च उपर्यध्यश्च ये लोका भूमे मित्रात्मजासते तेषां संस्थां प्रमाणं च भूलोकस्य च वर्णय तिर्यङ्मानुषदेवानां सरीसृपपत्रत्रिणां वदन्नः सर्गसंव्यूहं गार्भस्वेदद्विजोद्भिदां गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययाश्रयं सृजद श्रीनिवासस्य व्याजक्षोदारविक्रमं वर्णाश्रमविभागांश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्मादि वेदस्य च विकर्षणं यज्ञस्य च विधानानि योगस्य च पदप्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत् स्मृतं पाखण्डपदवैषम्यं प्रतिलोमनिवेशनं जीवस्य गतयो याश्च यावतीर्गुणकर्मजाः
दार्धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिम् दानस्य तपसो वाचि यच्चेष्टापूर्तयो फलम् प्रवासस्थास्य यो धर्मो यश्च पुंस उदापदे येन वा भगवां स्तुष्येत् धर्मयो निर्जनार्दनः सम्प्रसीदति वा येषाम् एदधाख्याहि चानघ अनुव्रतानां शिष्याणां पुत्राणां च द्विजोतम अनापृष्टमभिब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कतिदा प्रतिसङ्क्रमः तत्रेमं क उपासीरन् क ऊस्वीदनुशेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद् गुरुशिष्यप्रयोजनं निमित्तानि च तस्येह प्रोक्तान्यन्नकसूरुभिः स्वतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा एतान् मे पृच्छतः प्रश्नान् हरे कर्म विवित्सयां ब्रूहि मे ज्ञस्य मित्रत्वात् अजया नष्टचक्षुषः सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानघ जीवाभयप्रदानस्य न कुर्ववीरन् कलामपि श्रीशुक उवाच स इत्थेमपृष्टपुराणकल्पः कुरु प्रधानेन मुनिप्रधानः प्रवृद्धहर्षो भगवत्कथायां संचोदितस्तं प्रहसन्निवाह इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द ॐ नमो भगवते वासुदेवाय।